ओम पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। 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 ओम पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः।
ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः।
ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः।
ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः।
ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः।
ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः।
ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः।
ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः।